हरिकेतेभ्यो नमस्काराय नमः संभवाय च मयोद्भवाय च नमः शङ्कराय च मत्कराय च नमः शिवाय च शिवतराय च नमः पार्थाय च वार्ताय च नमः प्रतरणाय चोत्तरणाय च नमः तीर्थाय च गोल्याय च नमः कन्याय च भेन्याय च नमः दिगन्याय च प्रवासाय च नमः किकोटिलाय च गयणाय च नमः कवटिने च मूलतये च नमः इरिल्या यदर्व्याय च नमो प्रियाय च गोज्याय च नमः तल्व्याय च गेस्साय च नमो हृदजाय च निवेद्याय च नमः कात्याय च कपरेत्ताय च नमः तुर्याय च हर्द्याय च नमः पाक्कुद्र्याय च रस्याय च नमो लोप्याय चोल्लव्याय च नमः ऊर्व्याय च तूर्व्याय च नमः वर्णाय च वर्णददाय च नमः उत्कुरमाणाय च भिनते च नमः आगिरते च प्रगिरते च नमः इगुभ्यो धनुभ्यो नमो नमो